तत्पदस्य च वाक्यार्थो गिरेहं परिकीर्तितः, त्वं पदस्य च वाच्यार्थो जीव एव न संशयः। उभयोरैक्यमसिना पदेन प्रोच्यते बुधैः, वाच्यार्थयोर्विरुद्धत् स्वादैक्यं नैव घटेतः। लक्षणाथ प्रकर्तव्यात्तत्त्वमोश्रुतिसंस्तयोः चिन्मात्रं तु तयोर्लक्ष्यं तयोरैक्यस्य सम्भवः। तयोरैक्यं तथा ज्ञात्वा स्वाभेदेनाद्वयो भवेत्। देवदत्तसयेवायं जितिवल्लक्षणा स्मृता, स्थूलादिदेहरहितो ब्रह्म सम्पद्यते नरः। पञ्चीकृतमहाभूतसम्भूतस्थूलदेहकः, भोगालयोजराव्याधिसंयुतसर्वकर्मणां मेत्याभूतोऽयमाभाति स्फुटमायामयत्वतः। सोऽयं स्थूलवुपाधिः स्यादात्मनो मे नगेश्वर। ज्ञानकर्मेन्द्रिययुतं प्राणपञ्चकसंयुतं मनोबुद्धियुतं चैतत्सूक्ष्मं तत्कवयो विदुः। अपञ्चीकृतभूतोत्थं सूक्ष्मदेहोऽयमात्मनः द्वितीयोऽयमुपाधिः स्यात्सुखादेरवबोधकः। अनाद्यनिर्वाच्यमिदमज्ञानं तु तृतीयकः। देहोऽयमात्मनो भाति कारणात्मा नगेश्वर। उपाधिविलये जाते केवलात्मावशिष्यते। देहत्रये पञ्चकोशा अन्तस्था सन्ति सर्वदा। पञ्चकोशपरित्यागे ब्रह्मपुच्छं हि लभ्यते। नेति नेतीत्यादिवाक्यैर्मम रूपं यदुच्यते। न जायते म्रियते तत् कदाचिन् नायं भूत्वा न बभूव कश्चित् अजो नित्यश्च शाश्वतोऽयं पुराणो। न हन्यते हन्यमाने शरीरे हतं चेन्मन्यते हन्तुं हतश्चेन्मन्यते हतम्। उभौ तौ न विजानीतो नायं हन्ति न हन्यते। अणोरणीयान्महतो महीया नात्मास्य जन्तोर्निहितो गुहायां। तमक्रतु पश्यति वीतशोको धातु प्रसादान्महिमानमस्य। आत्मानं रतिनं विद्धि शरीरं रतमेव तु, बुद्धिं तु सारथिं विद्धि मनःप्रग्रहमेव च। इन्द्रियाणि हयानाहुर्विषयांस्तेषु गोचरान्। आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः। यस्त्वविद्वान् भवति चामनस्कश्च सदा शुचिः, न तत्पदमवाप्नोति संसारचाधिगच्छति।
यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्माद् भूयो न जायते विज्ञानसारथिर्यस्तु मनःप्रग्रहवान् नरः सोध्वनपारमाप्नोति मदीयं यत्परं पदं इत्थं श्रुत्वा च मत्या च निश्चित्यात्मानमात्मना भावयेन्मामात्मरूपां निदिध्यासनतोऽपि च योगवृत्ते पुरा स्वास्मिन् भावयेदक्षरत्रयम् देवी प्रणवसं यस्य ध्यानार्थं मन्त्रवाच्ययोः हकारस्थूलदेहः स्याद्रकारसूक्ष्मदेहकः ईकारः कारणात्मासो ह्रीङ्कारोऽहं तुरीयकम् एवं समष्टिदेहेऽपि ज्ञात्वा बीजत्रयं क्रमात् समष्टिव्यष्ट्योरेकत्वं भावयेन्मतीमान्नरः समाधिकालात् पूर्वं तु भावयेत्वैव माधृतः ततो ध्यायेन् निलीनाक्षो देवी मां जगदीश्वरं प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ निवृत्तविषयाकाङ्क्षो वीतदोषो विमत्सरः भक्त्या निर्व्याजया युक्तो गुहायां निस्वने स्थले हकारं विश्वमात्मानं रकारे प्रवीलापयेत् रकारं तैजसं देवमीकारे प्रवीलापयेत् ईकारं प्राज्ञमात्मानं ह्रीङ्कारे प्रवीलापयेत् वाच्यवाच कथाहीनं द्वैतभावविवर्जितम् अखण्डं सच्चिदानन्दं भावयेत्तच्चिकान्तरे इति ध्यानेन मां राजन् साक्षात्कृत्य नरोत्तमः मद्रूप एव भवति द्वयोरप्येकतायतः योगयुक्त्यानया दृष्ट्वा मामात्मानं परात्परम् अज्ञानस्य सकार्यस्य तत्क्षणेनाशको भवेत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां सप्तमस्कन्धे देवीगीतायां ज्ञानस्य मोक्षहेतुत्ववर्णनं नाम चतुस्त्रिंशोऽध्यायः।